ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरुच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु अपत्याधिकारप्रकरणं पठन्तः स्मः। अपत्याधिकारप्रकरणस्य अस्य अस्माकं क्रमे 42 पाठः गतपाठः सम्पन्नः। तस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठितं, सूत्रस्थः विचारः समापितः। तत्सूत्रम् आसीत् तद्राजस्य बहुषु तेनैव स्त्रियान् इति। तत्र सूत्रस्यास्य उदाहरणम् अर्थः च दृष्टः। अर्थस्तु विगतपाठे कृतः आसीत्। अत्र च अस्माभिः इक्ष्वाकवः, पञ्चालाः इत्यादीनि उदाहरणानि दृष्टानि। तत्रैव तर्हि कौरव्याः पशवः किञ्च रघोः पाण्ड्याः इत्यादीनि रूपाणि अपि तत्र साधवः इति अर्थं पुरस्कृत्य साधितानि। रघूणाम् अन्वयं वक्ष्ये इत्यादिषु तु अपि च यदुभिः निरुध्यमान यदुभिः इत्यादिषु तु रघुयदुशब्दयोः अपत्ये लक्षणया अस्माभिः प्रयोगसिद्धिः कृता, अपत्यार्थकप्रत्ययस्य अभावे अपि। तदनन्तरं सूत्रं पठितं कम्बोजा लुक् इति। कम्बोजशब्दात् तद्राज प्रत्ययस्य लुक् भवति। कम्बोजः, कम्बोजौ, कम्बोजाः इत्यादीनि एव रूपाणि भवन्ति। ततः परं कम्बोजादिभ्य इति वक्तव्यम् इति वार्तिकं पठितं। कम्बोजादिगणः एकः कल्पितः, तेन चोलः, शकः, केरलः, यवनः इत्यादीनि रूपाणि अपि सिद्धानि। काव्यस्य कम्बोजाः समरे इत्येव प्रयोगः साधुः अथवा सरलतया साधयितुं शक्यते। काम्बोजाः समरे इति प्रयोगे तु तत्र किञ्चित् अर्थान्तरस्य कल्पनां कृत्वा स्वस्य अभिजनः इत्यादि अर्थान्तरस्य कल्पनां कृत्वा तत्र प्रयोगः वृद्धिवर्णयुक्तः काम्बोजः नाम आदिवृद्धिवर्णयुक्तः अपि प्रयोगः साधयितुं शक्यते अर्थान्तरे अणप्रत्ययस्य विधानात्। तदनन्तरं स्त्रियामवन्ति कुन्तिकुरुभ्यश्च इति सूत्रम् अस्माभिः पठितं। तत्र अवन्ति, कुन्ति, कुरु इति एतेभ्यः शब्देभ्यः स्त्र्यपत्ये विवक्षिते तत्र तद्राजसंज्ञकस्य लुक् भवति इति अस्माभिः सूत्रं पठित्वा क्रमशः अवन्ति, कुन्ति, कुरूः इत्यादीनि उदाहरणानि साधितानि। ततः परं एतावान् विषयः अस्माभिः गतपाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः च इत्थं पङ्क्तिः आसीत्। कुरुरिति कुरुनादिभ्यः इति अण्यस्य लुक् इति। इदानीम् अस्य लुक् प्रपञ्चस्य कानिचन सूत्राणि इतोपि अस्माभिः वर्तन्ते पठनीयानि। तत्र अस्य पादस्य अन्तिमं सूत्रद्वयम् इदानीं पठनीयं वर्तते। तत्र प्रथमं भवति नाम
अन्तिमयोः द्वयोः सूत्रयोः प्रथमं सूत्रम् इत्थं भवति अतश्च इति। अस्य सूत्रस्य पदच्छेदः अतः इति षष्ठीविभक्तेः एकवचनं, च इति अव्ययपदम्। तत्र स्त्रियामवन्तिकुन्तिकुरुभ्यश्च इत्यस्मात् स्त्रियां, जनपदशब्दात् क्षत्रियादञ् इत्यस्मात् जनपदशब्दात् क्षत्रियात्, कम्बोजाल्लुक् इत्यस्मात् लुक्, ते तद्राजाः इत्यस्मात् तद्राजाः प्रत्ययः परश्च एतत् सर्वम् अत्र अनुवर्तते। प्रत्ययः इति अनुवर्तते। परश्च इत्यस्य अपेक्षा नास्ति, यतः एतेन प्रत्ययविधानं न क्रियते सूत्रेण। एतेन तु विहितस्य लुक् वक्ष्यते। व्याख्याता कथयति तद्राजस्याकारस्येति। अतः इत्यत्र षष्ठी अस्ति खलु, कस्य शब्दस्य? अत् इति शब्दस्य। तत्र च तपरकरणं कृतं वर्तते, नाम समकालस्य एव संज्ञा भविष्यति। ह्रस्वः अ इत्येव तत्र गृहीतः भविष्यति इत्यर्थः। अतः सूत्रार्थं कथयति पश्यन्तु। मूले तद्राजस्य अकारस्य स्त्रियां लुक् स्यात्, नाम तद्राजसंज्ञकः यः अकारः तस्य स्त्रियां नाम स्त्रीलिङ्गे लुक् भवति इत्युच्यते। एवं खलु अस्माभिः तादृशाः प्रत्ययाः पूर्वं विहिताः तद्राजप्रकरणे अथवा तद्राजसंज्ञकेषु तादृशाः प्रत्ययाः वर्तन्ते ये अरूपमात्राः वर्तन्ते, अर्थात् येषाम् अ इति अवशिष्यते। सः अरूपः प्रत्ययः अत्र विवक्षितः वर्तते। समीचीनम्। अग्रे कथयति व्याख्याता अतः इति तद्राजविशेषणं, नाम अतः इति यद् वर्तते सूत्रे तत् तद्राजस्य विशेषणं वर्तते। कथयति तद्राजात्मकस्य अकारस्य इत्यर्थः, नाम स एव अर्थः, नाम तद्राजसंज्ञकः यः आकारः तस्य इति अर्थः अत्र ज्ञातव्यः। स च ऐं वा अण् वा एतादृशाः प्रत्ययाः अस्माभिः तद्राजसंज्ञकाः पठिताः। ततः उदाहरणं प्रस्तौति ग्रन्थे शूरसेनी इति। तत्र अस्य उदाहरणस्य विग्रहः अस्माभिः कर्तव्यः भवति। शूरसेनस्य अपत्यं राजकुमारी वा इति तत्र विग्रहः। शूरसेनस्य अपत्यं स्त्री अथवा शूरसेनस्य राजकुमारी वा इति। यतः जनपदशब्दात् क्षत्रियादि इत्यनेन अस्य शब्दस्य जनपदवाचकत्वमपि वर्तते, क्षत्रियवाचकत्वमपि वर्तते। अतः शूरसेनस्य अपत्यं स्त्री इत्यस्मिन् अर्थे अपि अत्र प्रत्ययः भविष्यति। शूरसेनस्य अपत्यं तद्राजार्थे अपि भविष्यति, परन्तु स्त्रीलिङ्गे। अतः एव तत्र विग्रहे शूरसेनस्य राजकुमारी इत्यपि अस्माभिः तत्र विग्रहः कर्तव्यः। अग्रे कथयति तर्हि प्रकृते जनपदशब्दात् क्षत्रियादञ् इत्यनेन ऐ प्रत्ययः कस्मात् शब्दात्? शूरसेन इति शब्दात्। तत्र कथयति अयो लुकि केन लुक् क्रियते? अतश्च इत्यनेन।
यतः सूत्रस्य प्रवृत्तिः वर्तते। अयो लुकि प्रत्ययलक्षणमाश्रित्य खलु अपत्यप्रत्ययान्तत्वेन जातित्वात् ङीष् केन जातेरस्त्रीविषयादयो पदात् इति एवं खलु। नाम प्रत्ययस्य सत्त्वे तत्र जातित्वं गम्यते इति कुतः तद्धितशक्त्या। यतः शूरसेनस्य अपत्यं राजकुमारी अथवा शूरसेनस्य नैव शूरसेनस्य अपत्यं स्त्री अथवा शूरसेनस्य अपत्यं राजकुमारी क्षत्रियात् क्षत्रियायाम् उत्पन्ना चेत् जातित्वं गम्यते खलु। अतः प्रकृते जातित्वात् ङीष् भवति। तच्च तदर्थञ्च प्रत्ययस्य उपस्थितिः तत्र अपेक्षिता। अदृष्टा उपस्थितिः नाम प्रत्ययलोपे प्रत्ययलक्षणं। सम्यक्। अग्रे कथयति नलुमताङ्गस्य इति निषेधस्तु न नाम नलुमताङ्गस्य इति निषेधस्तु अत्र न भवति। कुतः ङीष् विधेः अङ्गकार्यत्वाभावात्। लुमता लुप्ते सति प्रत्ययलक्षणं तु भवत्येव परन्तु अङ्गकार्यं न भवति इत्युच्यते तेन वा न वा। ङीष् विधिः यदि यत्र कर्तव्यः तर्हि तु अङ्गकार्यं किमपि नास्ति। अङ्गं किं शूरसेना। अतः अङ्गकार्यत्वाभावात् प्रत्ययलक्षणम् अत्र न भवितुमर्हति इति तु न वक्तव्यं। वस्तुतः प्रत्ययलक्षणं सर्वथा भवति परन्तु प्रत्ययलक्षणे सति अङ्गकार्यं कर्तव्यं वा न वा इति तत्र निर्णीयते। यदि अङ्गकार्यं कर्तव्यं भवति तर्हि प्रत्ययलक्षणं न भवति। यदि अङ्गकार्यं किमपि नास्ति तर्हि प्रत्ययलक्षणं तु सर्वथा प्रवर्तते एव इति शब्दाधिकारादिषु अथवा तत्तत्प्रसङ्गे अस्माभिः प्रत्ययलोपे प्रत्ययलक्षणं नलुमताङ्गस्य इति च सूत्रपठनवेलायां तत्र अयं विषयः तत्र असकृत् स्फुटीकृतः वर्तते। अग्रे कथयति एवं मद्री मूले उदाहरणं दत्तं खलु मद्री इति। तर्हि कथं विग्रहः मद्राणाम् अपत्यं राजकुमारी वा। गत उदाहरणस्यापि विग्रहः बहुवचने एव वक्तव्यः। कथं शूरसेनानाम् अपत्यं राजकुमारी वा। यतः देशवाचकः शब्दः अपि एषः वर्तते स च बहुवचने प्रयुज्यते। यद्यपि भाष्यप्रामाण्यात् एकवचने अपि प्रयुज्यते। अतः विग्रहः न दुष्यति उभयथा अपि वक्तुं शक्यते। भवतु मद्राणाम् अपत्यं राजकुमारी वा इति विग्रहे मद्र इति शब्दात् ऐ प्रत्ययः केन तत्र द्व्यच् खलु एषः शब्दः। अतः तत्र अस्माकम् एतत् द्व्यङ्मगधकलिङ्गसूरमसादण इत्यनेन सूत्रेण अण इति प्रत्ययः अत्र वक्तव्यः। सम्यक्। अयञ्च अण अस्यापि अ इत्येव अवशिष्यते। अतः अतश्च इत्यनेन मद्र अञ् इत्यवस्थायां मद्र अण इत्यवस्थायाम् अणः लुक् भवति। सम्यक्। अत्रापि पूर्ववत् प्रत्ययलक्षणं समाश्रित्य जातेरस्त्रीविषयादयो पदात् इत्यनेन लुक् मद्री इति सिद्ध्यति। सम्यक्। अग्रे कथयति मूले तत्र कथं माद्रीसुतौ इति ह्रस्वः एव पाठः एवं खलु। कथं माद्रीसुतौ इति कथयति। प्रयोगः क्वचित् श्रूयते। कः माद्रीसुतौ इति।
नाम माद्र्याः सुतौ माद्री सुतौ कथं भवितुमर्हति? यतः मद्रशब्दात् अणः लुक्, मद्रशब्दश्च जनपदवाचकः क्षत्रियवाचकः, अतः ततः विहितः यः अण् द्वयं मगधकलिङ्गसूरमसादन इत्यनेन तस्य अणः लुक् खलु भवति। लुकि सति आदिवृद्ध्यादिकं न स्यात्, मद्रीसुतौ इत्येव वक्तव्यं। न च तत्र क्वापि पद्यादिषु तत्र काचित् समस्या अपि एतेन स्यात्। कुतः? यतः मा इति गुरुसंज्ञकः अथवा दीर्घः खलु कथञ्चिदपेक्षितः। सः तु ह्रस्वः अस्ति चेदपि परतः दकाररेफयोः संयोगे सति तस्य गुरुत्वं दीर्घत्वं वा लप्स्यते एव। अतः मद्रीसुतौ इत्येव वक्तव्यम् इति कथयति हरदत्तः। तत्र पदमञ्जरीकारः काशिकायाः प्रसिद्धः व्याख्याता, महान् प्रकाण्डः, तत्र महान् विद्वान्, विद्वत्प्रकाण्डं समीचीनं। तर्हि तत्र किमुच्यते? ह्रस्व एव पाठः इति हरदत्तः। नाम मद्रीसुतौ इत्येव अस्मिन् काव्यप्रयोगे प्रयोगः कर्तव्यः, माद्रीसुतौ इति न वक्तव्यम् इति। दीक्षितस्तु किं कथयति? भर्गादित्वं वा कल्प्यम् इति। समीचीनं। तत्र न प्राच्यभर्गादियौधेयादिभ्यः अचिरेण अग्रिमं सूत्रं पठिष्यते। नाम भर्गादि नाम प्राच्यभर्गादियौधेयादयः ये सन्ति ये सन्ति शब्दाः, तेषु मद्रशब्दस्यापि अन्तर्भावः कर्तव्यः। तेन तत्र अतश्च इत्यनेन प्राप्तः यः लुक् सः न भविष्यति, तेन माद्री इति रूपं सेत्स्यति, आदिवृद्धिः भविष्यति, अण् तत्र स्थास्यत्येव। अतः एवं प्रयोगः यदि शिष्टः क्वापि दृश्यमानः वर्तते तर्हि भर्गादिगणे अस्य मद्रशब्दस्य अन्तर्भावं कृत्वा आदिवृद्धे नाम अतश्च इत्यनेन अणः लुकः निवृत्तिः कर्तुं शक्यते, येन आदिवृद्ध्यादिकं विधाय माद्री इति रूपं लभ्येत इति तत्र उक्तम्। समीचीनं। नाम उपायान्तरं दीक्षितेन प्रदत्तं तावदेव भवतु। नाम एतावानेव विशेषः च अस्मिन् सूत्रे वर्तते। तत्सूत्रञ्च अधुना अस्माभिः पठनीयं वर्तते, यस्य आलम्बनं माद्री इति शब्दस्य साधनाय दीक्षितेन स्वीकृतम्। किं कथयति पश्यन्तु। येभ्यः नैव आदौ सूत्रं पठनीयं। न प्राच्यभर्गादियौधेयादिभ्यः इति। न इति अव्ययं भवति, प्राच्यभर्गादियौधेयादिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। तत्र चतुर्थाध्यायस्य प्रथमस्य पादस्य च अन्तिमम् इदं सूत्रं भवति। अष्टाध्याय्याम् अत्र प्रकरणे तु इदं नान्तिमम्। अत्र तु इदानीं मध्ये पुनः प्रकरणे प्रविश्य पुनः अन्यानि अपि सूत्राणि कानिचन यानि न पठितानि तानि अपि प्रकरणान्ते ग्रन्थकारः अग्रे कथयिष्यति। एवं तर्हि तत्र विग्रहः ज्ञातव्यः। भर्गः आदिः येषां ते भर्गादयः। समीचीनं। बहुव्रीहिसमासः भवति।
यौधेयः आदिः येषां ते यौधेयादयः अत्रापि बहुव्रीहिः अस्ति। इदानीं विग्रहः वक्तव्यः। प्राच्यश्च भर्गादयश्च यौधेयादयश्च प्राच्यभर्गादियौधेयादयः तेभ्यः प्राच्यभर्गादियौधेयादिभ्यः इति इतरेतरयोगद्वन्द्वसमासः अत्र भवति। प्रकृते स्त्रियामवन्ति कुन्तिगुरुभ्यश्च इत्यस्मात् स्त्रियाम् इत्यनुवर्तते। ते तद्राजाः इत्यस्मात् तद्राजाः इति। कम्बोजा लुक् इत्यस्मात् लुक्, जनपदशब्दात् क्षत्रियादि इत्यस्मात् जनपदशब्दात् क्षत्रियात् प्रत्ययः, एतेषाम् अनुवर्तनम् अत्र भवति। सम्यक् किं कथयति व्याख्याता तत् पश्यामः। न प्राच्य एभ्य इति, अर्थात् मूले सूत्रार्थः कृतश्चेत् द्रष्टव्यं। कथयति एभ्यः तद्राजस्य न लुक्। एभ्यः केभ्यः? सूत्रे ये पठिताः तेभ्यः। सम्यक्। तत्र प्राच्यवाचकाः शब्दाः, भर्गादिगणे पठिताः शब्दाः, किञ्च यौधेयादिगणे पठिताः च शब्दाः। समीचीनम्। अस्मिन् सूत्रे एतेन सूत्रेण गणद्वयं ध्वन्यते, अर्थात् गणद्वयस्य अत्र चर्चा वर्तते। अतः वयं गणद्वयस्यापि आदौ ये शब्दाः सन्ति तेषां पाठं कुर्मः। प्रथमः गणः कः अत्र प्रोक्तः? भर्गादिगणः। तत्र शब्दाः इत्थं कथं? भर्ग, करूष, कङ्कय, कश्मीर, साल्व, सुस्थाल, उर्स्, कौरव्य, एषः भर्गादिगणः। ततः यौधेयादिगणं पश्यन्तु। तत्र शब्दाः एवं सन्ति: यौधेय, शौक्रेय, शौभ्रेय, ज्यावाणेय, धार्तेय, त्रिगर्त, भरत, उशीनर, एते शब्दाः यौधेयादिगणे पठिताः वर्तन्ते। सम्यक् व्याख्याता कथयति एभ्यः। एभ्यः नाम केभ्यः? मूले उक्तं खलु, एभ्यः तद्राजस्य न लुक् इति खलु उक्तं। तर्हि एभ्यः नाम केभ्यः? तत् कथयति प्राच्येभ्यः भर्गादिभ्यः यौधेयादिभ्यश्च इत्यर्थः। समीचीनम्। अग्रे उच्यते, अग्रे उदाहरणानि द्रष्टव्यानि सन्ति, ततः अग्रे कथयिष्यते। मूले पङ्क्तिं पश्यन्तु। उदाहरणानि युगपत् प्रदत्तानि सन्ति। पाञ्चाली, वैदर्भी, आङ्गी, वाङ्गी, मागधी, एते प्राच्याः। एते प्राच्याः इति उक्तं खलु, नाम एते शब्दाः प्राच्यवाचकाः वर्तन्ते इति। तत्र कथयति व्याख्याता क्षत्रियाः इत्यर्थः। अग्रे च कथयति यथा यथम् अयः आणश्च न लुक्। तत्र मम पुस्तके, मम प्रकाशने, मम सविधे यत् प्रकाशनम् अस्ति तत्र अणश्च लुक् इति उक्तवान् अस्ति। तत्र किञ्चित् परिष्कारं कुर्वन्तु, तन्न सङ्गतं। तत्र अणश्च एतदनन्तरं न लुक् इति योजयन्तु, अन्यथा विषयः भ्रमाय भवति। अत्र मध्ये न इति अपेक्षितः एव। समीचीनम्। अस्तु, एकमेकम् उदाहरणानि पश्यामः। किमस्ति आदौ? पाञ्चाली इति। तर्हि तत्र
तदेव पञ्चालानाम् अपत्यं स्त्री अथवा पञ्चालानां राजकुमारी इत्यस्मिन् अर्थे पञ्चाल आम् इत्यस्मात् जनपदशब्दात् क्षत्रियादञ् इत्यनेन सूत्रेण अञ् प्रत्ययः क्रियते। तस्य अतश्च इत्यनेन लुक् प्राप्तः, परन्तु न प्राच्यभर्गादि औधेयादिभ्यः इत्यनेन लुक् न भवति। अतः पञ्चाल ऐ आदिवृत्तिः पाञ्चाल अ लकारोत्तरवर्तिनः अकारस्य लोपः पाञ्चाल अपाञ्चाल सुप्रत्ययः सस्य ऋत्वविसर्गे सति पाञ्चालः इति रूपं तत्र सिद्ध्यति। सम्यक् अग्रे कथयति। अग्रिमम् उदाहरणं वैदर्भी इति। तत्रापि एवमेव विग्रहः। विदर्भाणाम् अपत्यं स्त्री अथवा विदर्भाणां राजकुमारी। सम्यक् प्रकृते तदेव विदर्भ इति शब्दः वर्तते खलु, अतः अत्रापि जनपदशब्दात् क्षत्रियादञ् इत्यनेन सूत्रेण अञ् प्रत्ययः तस्य लुक् प्राप्यते, परन्तु लुक् न भवति। केन? न प्राच्यभर्गादित्यादिसूत्रेण। अतः आदिवृद्ध्यादिकं कृत्वा वैदर्भी इति रूपं सिद्ध्यति। सम्यक् अयं तत्त्वात् तदेव प्रकृते नाम यथा पूर्वं तत्र शूरसेनी इत्यादिषु जातेरस्त्रीविषयादयो पदात् इत्यनेन तत्र उक्तः खलु विषयः, नाम ङीष् भवति, परन्तु प्रकृते शारङ्गरवादि अयो ङीन् इति अस्माभिः सूत्रं पठितमस्ति खलु पूर्वं। तत्र शारङ्गरवाद्ययो ङीन् नाम शारङ्गरवादिगणे पठिताः सन्ति ये शब्दाः, ते अयप्रत्ययान्ताः च ये सन्ति शब्दाः तेभ्यः ङीन् प्रत्ययः भवति। अतः अत्र स्त्रियां ङीन् प्रत्ययः अवगन्तव्यः, तस्य इ अवशिष्यते। एवं खलु। अतः तत्र ङीनि सति पाञ्चाली इति रूपं सिद्ध्यति। तथा चेत् गतसूत्रे प्रत्ययलक्षणं समाश्रित्य व्याख्यात्रा जातित्वात् ङीष् इति उक्तः खलु। शूरसेनी इत्यत्र पश्यन्तु, अपि च मद्रि इत्यत्र जातित्वात् ङीष् इति खलु अस्माभिः प्रतिपादितः। तर्हि तत्रापि अयं तत्त्वात् ङीन् कुतः न? यद्यपि अत्र एषः ङीनं न वदन्नस्ति। कः? नाम व्याख्याता। परन्तु अयं प्रत्ययः यदि अस्ति तर्हि जिज्ञासा भवत्येव खलु, यत् अयं तत्त्वात् ङीन् अत्र स्यात् वा न वा? अतः अत्र चिन्तनीयम् अस्ति। यतः पूर्वं प्रत्ययलक्षणत्वेन आश्रितश्चेदपि अयं तत्त्वं तु भवत्येव तस्य प्रत्ययलक्षणत्वानन्तरं वा अयं तत्त्वं स्यात्। तर्हि तत्र शारङ्गरवाद्ययो ङीन् नाम शारङ्गरवादिगणे यः अपि च अयन्ताः च ये वर्तन्ते तेभ्यः ङीन् इति प्रत्ययः भवति इति खलु वक्तव्यम्। इत्थमेव च तत्र विगृह्यते। अस्माभिः पठितं तत् सूत्रं पूर्वं। शारङ्गरवादिभ्यः अयन्तेभ्यः च प्रातिपदिकेभ्यः तत्र उदाह्रियते च किं वैदी विदस्यापत्यं स्त्री वैदी, तत्र तदेव
बिदादिगणपाठात् अस्माभिः अन्वृष्यानन्तर्ये बिदादिभ्यो युङ् इति सूत्रं पठितमेव। अतः अत्रापि ङीनाभाव्यम्। अत्र ङीनाभाव्यं यदि तर्हि गतसूत्रेपि ङीनाभाव्यं खलु इति पक्षः उत्तिष्ठति। अथवा अयन्तङीनः जातिलक्षणः ङीष् अपवादः भवति वा इति एकवारं चिन्तनीयम् अस्ति। तयोः बाध्यबाधकभावः कश्चन अस्ति वा इति। परन्तु अयन्तलक्षणस्य ङीनः यदि जातिलक्षणः ङीष् बाधकः स्यात् तर्हि अयन्तलक्षणस्य ङीनः प्रयोजनं किम्? तर्हि अयन्तलक्षणस्य ङीनः प्रयोजनं तत्र स्यात् यत्र जातिवाचकेभ्यः अय न विहितः। तर्हि जातिवाचकेभ्यः नाम अयि सति क्व जातिवाचकत्वं न गम्यते तादृशानि उदाहरणानि तु द्रष्टव्यानि। सम्यक्। सद्यः क्वचित् टीकानन्तरम् अन्यस्यां टीकायां ङीनः विधानं मया दृष्टं। युक्तिः युज्यते अपि, यतः तत्र अयन्तत्वम् अस्य वर्तते इति कृत्वा। भवतु नाम सद्यः अयन्तत्वात् ङीनमेव अत्र चिन्तयामः। गतसूत्रे कदाचित् जातित्वम् आदाय तत्र नाम ङीनः अप्रवृत्तौ जातित्वम् आदाय व्याख्यात्रा तत्र ङीष् विधिः उक्तः स्यात्। परन्तु तथा चेत् अत्रापि तथा भाव्यमेव खलु, यतः अर्थे भेदः नास्ति। तर्हि अत्रापि ङीषा भाव्यमेव। यद्यपि व्याख्यात्रा एते विचाराः न उपस्थापिताः वर्तन्ते, व्याख्यातुः मते तु पूर्वं ङीषेव अस्ति, परन्तु कश्चन विचारः अत्र चिन्तनाय उपस्थापितः तावदेव। इदमित्थन्तया निर्णयाय तु तदेव जातिलक्षणङीषी अयन्तलक्षणङीनी च बाध्यबाधकभावः सकृत् चिन्तनीयः। यदि नास्ति तर्हि तु ङीना एव अत्र भाव्यम् इति निश्चप्रचम्। भवतु। अग्रिमम् उदाहरणं किम्? आम्, वाङ्गी इति वैदर्भी इति साधितं खलु। आङ्गी ततः पूर्वमस्ति आङ्गी। आङ्गी इति द्वेच् वर्तते, अतः तत्र द्वङ्मगधकलिङ्गसूरमसादण् इत्यनेन अण इति प्रत्ययः अत्र भविष्यति। समीचीनं। ततः तस्य लुक् प्राप्तः भवति अतश्च इत्यनेन विग्रहः कथम्? अङ्गस्य अपत्यं स्त्री, अङ्गानाम् अपत्यं स्त्री, अङ्गानां राजकुमारी वा इति अर्थः। अतः अण्णन्तत्वात् अणप्रत्ययस्य लुक् प्राप्तः। न प्राच्यभर्गादित्यादिसूत्रेण तस्य निषेधः। अण तथैव तिष्ठति, आदिवृद्ध्यादिकं कृत्वा आङ्गी, स्त्रीप्रत्ययञ्च विधाय आङ्गी इति रूपं सिद्ध्यति। अण्णन्तत्वात् ङीपः प्रसक्तिः अत्र द्रष्टव्या। व्याख्यातुः मते जातित्वं पुरस्कृत्य यदि अत्र विचारः कर्तव्यः तर्हि तु ङीष् अत्र प्रवर्तनीयः। भवतु। अग्रिमम् उदाहरणं वाङ्गी। कथं विग्रहः? वङ्गस्य अपत्यं, वङ्गानाम् अपत्यं स्त्री अथवा वङ्गानां राजकुमारी इति। पूर्ववत् तत्र अणप्रत्ययः द्व्यजलक्षण अण्, ततश्च तत्र आदिवृद्धिः नाम लुक् प्राप्तः भवति। लुकः निषेधः, आदिवृद्ध्यादिकं कृत्वा अलोपादिकं कृत्वा वाङ्ग, तस्मात् स्त्रीप्रत्यये सति ञां तत्र वाङ्गी इति रूपं सिद्ध्यति। समीचीनम्। अग्रे मागधी इति
मगधस्य अपत्यं मगधानाम् अपत्यं स्त्री अथवा मगधानां राजकुमारी, एवं खलु। तर्हि प्रकृते मगधशब्दः साक्षात् द्व्यङ्मगध इति सूत्रे पठितः खलु। अतः द्व्यङ्मगधकलिङ्गसूरमसादण इत्यनेन सूत्रेण अणप्रत्ययः भविष्यति। सम्यक्। तस्य च लुक्, अतः नाम तदेव लुक् प्राप्तः केन, अतश्च इत्यनेन, परन्तु प्रकृतसूत्रेण लुकः निषेधः। अतः मगध अण आदिवृद्धिः जातिलक्षणङीषि सति मागध इ मागधी इति रूपं सिद्ध्यति। एवमस्ति विषयः। ततः अग्रे एते तु इमानि प्राच्यसम्बद्धानि उदाहरणानि प्रदत्तानि। सम्यक्। अधुना तत्र भर्गादिगणे पठितेभ्यः शब्देभ्यः तद्राजसंज्ञकस्य न लुक् न भवति अथवा अलुक् भवति इत्येतस्य उदाहरणानि अग्रे वक्ष्यन्ते। कथयति व्याख्याता भर्गादीन् उदाहरति इति। कानि उदाहरणानि दत्तानि? भार्गी, कारूषी, कैकेयी इति इमानि उदाहरणानि प्रदत्तानि। तर्हि तत्र भर्गाणाम् अपत्यं स्त्री इति इति विग्रहे, अथवा भर्गाणाम् राजकुमारी नाम भर्गदेशानां राजकुमारी इति वा विग्रहे भर्ग इति शब्दात् तत्र अण् खलु, केन द्व्यङ्गमगधकलिङ्गसूरमसादण् इति, एवं किल। अतः तत्र भवन्तः तत्र द्व्यङ्मगधकलिङ्गसूरमसादण् इत्यत्र तु द्व्यचकस्य नाम तत्र उदाहरणानि दृष्टानि आङ्गः वाङ्गः सौह्मः मागधः न सौह्मः इत्येतानि। ततः मागधः कालिङ्गः सौरमसः। तत्र अयं शब्दः भर्गशब्दस्तु न पठितः। सत्यं, द्विजलक्षणः अस्ति खलु। अतः द्व्यङ्मगधकलिङ्गसूरमसादण इत्यनेन एव अत्र अण् विधातव्यः। सम्यक्। तर्हि भर्गशब्दात् अणि सति तस्य लुकः प्राप्तिः भवति। केन? अतश्च, परन्तु न प्राच्यभर्गादि इत्यनेन सूत्रेण इत्यादिना सूत्रेण निषेधः। अतः तदेव पूर्वत आदिवृद्ध्यादिकं कृत्वा भार्ग ततः ङीषि सति भार्गी इति रूपं सिद्ध्यति। सम्यक्। ततः अपरः प्रयोगः दत्तः कारूषी। करूषशब्दः तत्र भर्गादिगणे पठितः खलु अस्माभिः। द्वितीयः एव शब्दः वर्तते करूष इति। तर्हि कथं विग्रहः? करूषाणाम् अपत्यं करूषाणां राजकुमारी इति वा विग्रहः तत्र क्रियते। तस्मिन् विग्रहे सति तत्र तदेव प्रत्ययः कः विधातव्यः इति चेत् जनपदशब्दात् क्षत्रियादीन्तेन अञ् एव वक्तव्यः। मानवः तद्राजसंज्ञकः प्रत्ययः। यतः एषः द्व्यजलक्षणः नास्ति, पुनः कलिङ्गसूरमसादण नाम कलिङ्गसूरमस इत्यादिषु अपि अस्य अन्तर्भावः न भवति।
अतः अस्य अणः यः लुक् वर्तते तस्य लुकः अत्र प्राप्तिः दर्शनीया। सम्यक्। परन्तु एतेन सूत्रेण तस्य लुकः निषेधः। अतः तत्र ऐ सति आदिवृद्ध्यादिकं कृत्वा तत्र कारूष इति शब्दात् अयन्तलक्षण ङी प्रत्यये सति कारूषी इति रूपं सिद्धं भवति। सम्यक्। अग्रिमम् उदाहरणं दत्तं कैकेयी इति। तत्र विग्रहः कथं? केकयानाम् अपत्यं स्त्री अथवा केकयदेशानां राजकुमारी इति। केकयदेशस्य राजकुमारी इति वा विग्रहः तत्र कर्तव्यः। तेन तत्र अस्मिन् विग्रहे सति केकय इति शब्दात् तत्र प्रत्ययः कः? केकय इति शब्दः द्व्यच्कः नास्ति। अतः तत्र जनपदशब्दात् क्षत्रियादञ् इत्यनेन ऐ वक्तव्यः इति मम भाति। तस्मात् प्रकृते तस्य अयः लुक् दर्शनीयः अतश्च इत्यनेन, परन्तु न प्राच्यभर्गादिऔधेयादिभ्यः इत्यनेन निषेधः। एवं खलु? मगधकलिङ्गसूरमसादण तत्र तु परिगणिताः एव शब्दाः सन्ति अणप्रत्ययाय। तत्र च केकयशब्दः न दृश्यते इति कृत्वा प्रत्ययान्तरमेव खलु तत्र विधेयम्। अतः तस्य प्रत्ययान्तरं तर्हि कः? ऐ इति यः सामान्येन विहितः वर्तते तस्य प्रत्ययस्य लुक् प्राप्तः, परन्तु न प्राच्यभर्गादिऔधेयादिभ्यः इत्यनेन निषेधः। अतः तत्र कैकेय यकारोत्तरवर्तिनः अकारस्य लोपः, कैकेयी कैकेय अयन्तलक्षण ङी प्रत्ययः अत्र प्राप्तः भवति। कैकेयी इति रूपं सिद्धं भवति। सम्यक्। अग्रे कश्चन विचारः अत्र कैकेयी शब्दम् आदाय उपस्थाप्यते। यद्यपि एतावता अस्माभिः प्राच्यवाचकानां शब्दानां व्यवस्था दृष्टा, नाम तेभ्यः लुक् न भवति। पुनः भर्गादिगणे पठिताः सन्ति ये शब्दाः तेभ्यः लुक् न भवति इत्यपि व्यवस्था दृष्टा। अधुना अग्रे तावत् यौधेयादिगणे पठिताः सन्ति ये शब्दाः तेभ्यः शब्देभ्यः लुकः व्यवस्था द्रष्टव्या अस्ति। अलुकः व्यवस्था अग्रे द्रष्टव्या वर्तते, परन्तु ततः पूर्वं कैकेयी इति शब्दविषये काचित् चर्चा अत्र अस्ति। कथयति, किं कथयति पश्यन्तु। केकयी इत्यत्र तु नाम प्रयोगः श्रूयते एकः, केकयी इति। जन्यजनकभावलक्षणे पुंयोगे ङीष् इति। एवं खलु? केकयी इति प्रयोगः अपि साध्यते। सम्यक्। केकस्य अपत्यं कन्या इति। पश्यन्तु, अत्र आदिवृद्धिः न दृश्यते। केकयी इति अस्माभिः रूपं किं साधितं? कैकेयी इति रूपम् अस्माभिः साधितं। सम्यक्। तर्हि विशिष्टः विचारः अत्र कः वर्तते इति चेत्,
नाम अत्र सामान्येन यः कश्चन वर्तते तस्य नाम वर्तते केकया इति। तस्य अपत्यं स्त्री केकयी इति रूपं साध्यते। नाम तत्र यदा केकयः कश्चन वर्तते क्षत्रियः, तस्य अपत्यं स्त्री, नाम तत्र जनपदवाचकत्वस्य विवक्षा न क्रियते। एवं खलु? तद्राजसंज्ञकः प्रत्ययः तु कदा भविष्यति? यदि तत्र जनपदवाचकत्वमपि क्षत्रियवाचकत्वमपि तस्य शब्दस्य स्वीक्रियते वा न वा? तर्हि केकयानां राजकुमारी इति अर्थः यदा विवक्षितः न भवति, केवलं केकयः कश्चन वर्तते तस्य अपत्यं स्त्री इत्येव यदा अर्थः अपेक्षितः भवति। सम्यक्। तर्हि तत्र न तु तद्राजसंज्ञकः प्रत्ययः भवति। कुतः? यतः उभयार्थस्यापि तत्र विवक्षा नास्ति प्रयोक्तुः। तद्राजसंज्ञकः प्रत्ययस्तु तदैव प्रवर्त्स्यति यदि केकयशब्दः अस्माभिः जनपदवाचकः अपि स्वीकरिष्यते, अपि च क्षत्रियवाचकः अपि स्वीकरिष्यते। तर्हि तत्र उच्यते केवलक्षत्रियवाचकत्वमेव स्वीकुर्मः, जनपदवाचकत्वं न स्वीकुर्मः, तद्विवक्षाधीनम् इति ग्रन्थकारः कथयन्नस्ति अत्र। तद्विवक्षाधीनम्। अतः तत्र केवलं क्षत्रियवाचकत्वमेव केकयशब्दस्य स्वीक्रियते। तर्हि तस्य केकस्य अपत्यं स्त्री केकयी इति भवति। तत्र केकयी इति अपत्यार्थकप्रत्ययविना अपि सिद्ध्यति इति कथयन्नस्ति व्याख्याता। यतः अपत्यार्थकः यदि प्रत्ययः अत्र आगतः अण् इत्यादिः कश्चन, तर्हि तु आदिवृद्धिः भविष्यत्येव वा न वा? तर्हि तु कैकेयी इत्येव तत्र प्रयोगः वक्तव्यः। परन्तु एषः कथयन्नस्ति ग्रन्थकारः, नाम अपत्यार्थकप्रत्ययं विना अपि प्रकृते तत्र केकयी इति रूपं साधयितुं शक्यते। कथं? तत्र कथयति, मूले कथयति, केकयी इत्यत्र तु जन्यजनकभावलक्षणे पुंयोगे ङीष् इति। जन्यजनकभावलक्षणः पुंयोगः ङीष्कः इति चेत् पुंयोगादाख्यायाम् इति सूत्रम् अस्माभिः स्त्रीप्रत्ययप्रकरणे पठितम् अस्ति, भवन्तः जानन्ति। सम्यक्। अत्र व्याख्याता कथयति, पश्यन्तु, अत्र यद्वक्तव्यं तद् पुंयोगादाख्यायाम् इत्यत्र उक्तं। नाम तत्र अस्माभिः अयं विषयः उक्तः वर्तते। इदानीं पुंयोगादाख्यायाम् इत्यत्र किम् उक्तं तदर्थं भवन्तः एकवारं स्मरन्ति अथवा पुंयोगादाख्यायाम् अत्रत्य व्याख्यां पठन्ति तदा ज्ञास्यते। तत्र गोपशब्दमादाय विचारः कृतः। एवं खलु? गोपस्य स्त्री गोपी। तर्हि पश्यन्तु, प्रथमं भागम् उद्घाट्य पश्यन्तु, तत्र पुंयोगादाख्यायां व्याख्यायामेव, पुंयोगादाख्यायाम् इत्यस्य सूत्रस्य व्याख्यायामेव किं कथितं पश्यन्तु पुनः, विषयः स्मृतः भविष्यति। तत्र कथयति गाः पातीति गोपः, आतोनुपसर्गेकः कथयति, तज्जायायां तु
गोरक्षणाभावेऽपि तद्भार्यात्वात् तद्व्यपदेशः तज्जायां नाम तत्पत्न्याम् इत्यर्थः। ततश्च पुंयोगमाश्रित्य लक्षणया स्त्रियां वर्तमानत्वात् ङीषि यस्येति च इति अकारलोपः इति भावः नाम गोपीति रूपं सिद्ध्यति इत्यर्थः। ततः अग्रे उक्तवान् हरेः स्त्री शम्भोः स्त्री इत्यादौ न ङीष् स्त्रीप्रत्ययविधिप्रकरणे अतः अनुवृत्तेः। अयं कश्चन भिन्नः विचारः अग्रे कथ्यते। या तु स्वयमेव गाः पाति न तु गोपस्य स्त्री इतः अस्ति मुख्यः विचारः। स्वयमेव गाः पाति न तु गोपस्य स्त्री सा तु गोपा नाम तत्र टावेव भवति। तत्र गोपशब्दस्य स्वतः एव स्त्रियां वृत्त्या पुंयोगात् अवृत्तेः नाम पुंयोगः तत्र नास्ति। इतः अग्रे इतोपि मुख्यः विषयः अस्ति, पश्यन्तु। न च गोपस्य माता श्वश्रूः मातुलानि वा गोपी इति स्यादिति वाच्यम्। किमुक्तं तत्र अग्रे कथयति नाम गोपस्य माता श्वश्रूः मातुलानि वा गोपी न भवति, परन्तु गोपस्य स्त्री या पत्नी वर्तते सा एव गोपी इति भवति। तत्र भाष्यप्रामाण्यं दत्तं किम् अकुर्वती पापं भर्तृकृतान् वधबान्धवादीन् यथा लभते नाम काचित् पापं न कुर्वती अपि तत्र भर्तृकृतान् वधबान्धवादीन् यथा लभते नाम भर्तृकृतान् नाम पत्या यद्वधादिकं क्रियते अथवा बन्धादीन् वधबन्धादीन् यथा लभते नाम पत्युः कर्मणां दुष्कर्मणामपि पापानां फलं यथा प्राप्नोति। एवं तच्छब्दमपि एवं स्त्रीत्वविवक्षायां सः शब्दः अपि पत्युः धर्मान् प्राप्नोति इति कथयति। इति भाष्यस्वारस्येन जायापत्यात्मकस्य एव पुंयोगस्य विवक्षितत्वात् इति। जायापत्यात्मकः तत्र एवं विग्रहः नाम जाया नाम पत्नी, पतिः नाम भर्ता, जायायाः पत्युः च यः पुंयोगः तस्य एव विवक्षा तत्र वर्तते। तत्र अग्रे उक्तं दुहितरी केकयी, दुहितरी नाम पुत्री, पुत्र्यर्थे केकयी देवकी इत्यादयस्तु गौरादौ पाठ्याः इति शब्देन्दुशेखरे स्थितम्। नागेशः तत्र कथयति केकयी इत्यादीनि यानि रूपाणि तत्र ङीष् यदि वक्तव्यः तर्हि तेषां तत्र गौरादिगणे पाठः कर्तव्यः इति कथयति। एवं खलु। तर्हि गौरादिगणे पाठसामर्थ्यात् तत्र ङीष् प्रत्ययः वक्तव्यः इति उच्यते। परन्तु नाम तत्र एतावता किं जातं नाम जायायाः पत्युश्च नाम पतिपत्न्योः एव पुंयोगः सम्भवति नान्येषाम् इति उच्यते। परन्तु दीक्षितस्तु किं कथयति अत्र उदाहरणेन ज्ञायते। किं कथयति पश्यन्तु। केकयी इत्यत्र तु जन्यजनकभावलक्षणे पुंयोगे ङीष् नाम तेन पितुः पुत्र्याः च अपि पुंयोगः मन्यमानः अस्ति। अतः तादृशं पुंयोगं पुरस्कृत्य सः अत्र ङीषं प्रतिपादयन् अस्ति। परन्तु नागेशेन भाष्यप्रामाण्यं पुरस्कृत्य तन्निरस्तं कृतं वर्तते। नाम जायायाः पत्युः च एव सम्बन्धे विवक्षिते पुंयोगः तत्र वक्तव्यः नान्यत्र। अतः अत्र मतभेदः। परन्तु नागेशस्य युक्तौ प्रामाण्यम् अस्ति एव। केकयी इति तत्र नाम तदेव गौरादिगणे सः शब्दः पठनीयः।
तर्हि तत्र ङीष् वक्तव्यः, परन्तु पुंयोगादाख्यायाम् इत्यनेन षिद्गौरादिभ्यश्च इत्यनेन वक्तव्यः। एवं खलु? तत्र केकयशब्दस्य स्त्रीत्वे विवक्षिते ङीष् वक्तव्यः। तदुच्यते खलु, षिद्भ्यः प्रातिपदिकेभ्यः गौरादिभ्यश्च स्त्रियां नाम स्त्रीत्वविवक्षायां ङीष् वक्तव्यः। तर्हि तत्र अपत्यादि अर्थः नान्तर्भवति। सामान्येन तत्र स्त्रीत्वविवक्षां विधाय ङीष् उच्यते, तावदेव। अतः तया रीत्या एव केकयी इति रूपं साधनीयम् इति कथयति एषः, इति नागेशस्य मतं। दीक्षितस्तु स्पष्टमेव कथयति, पश्यन्तु अत्र किं जन्यजनकभावलक्षणे पुंयोगे ङीष् अर्थात् पुंयोगादाख्यायाम् इत्यनेन एव अत्र ङीष् प्रत्ययः भवति इति। तेन न केवलं जायायाः अर्थात् पत्न्याः पत्युः च योगः पुंयोगः गृहीतः वर्तते, परन्तु पितुः पुत्र्याः अपि पुंयोगः तत्र गृहीतः वर्तते। यतः पिता पुमान्, तस्य योगेनैव कन्या जाता अस्ति खलु अग्रे इति दीक्षितः कथयन् अस्ति। अतः एतया युक्त्या नाम पुंयोगलक्षणङीषा एव केकयी इति रूपमपि साधितं। तर्हि तत्र पुंयोगे सति यदि ङीष्, तर्हि अपत्यार्थकस्य प्रत्ययस्य अपेक्षा एव नास्ति। अतः साक्षात् केकयशब्दात् ङीषि सति केकयी इति रूपं सेत्स्यति एव खलु। अतः केकयी इत्यपि प्रयोगः एवं रीत्या सिद्ध्यति। कैकेयी इति तु अस्माभिः साधितमेव। समीचीनम् इति दीक्षितस्य मतं। व्याख्यात्रा अत्र विस्तरेण पूर्वं विचारः कृतः अस्ति, अतः एतावदेव उक्तवान्। किं पुंयोगादाख्यायाम् इत्यत्र उक्तम्, अत्र यद् वक्तव्यं तत्सर्वं तत्र उक्तं, तत्र गत्वा पश्यन्तु भवन्तः इति। सम्यक् भवतु नाम। इदानीं वयं यौधेयादिगणे पठितानां शब्दानां विचारणं करिष्यामः। यौधेयादिगणे यौधेय शौक्रेय इत्यादयः शब्दाः अस्माभिः पठिताः एव। तत्र कथयति, व्याख्याता कथयति, अथ यौधेयादिभ्यः लुक् प्रतिषेधं दर्शयितुमाह इति। युधा शुक्रा इत्यादिना मूले पश्यन्तु। युधा शुक्रा आभ्यां द्व्यचः इति ढक् नाम मूलतः रूपसिद्धिं कथयन् अस्ति। उदाहरणं तु किं साधनीयमस्ति, यौधेयी अपि च शौक्रेयी शौभ्रेयी अन्येपि शब्दाः तत्र द्रष्टव्याः गणे। तत्र आरम्भात् परमप्रकृतेः आरभ्य तत्र प्रक्रियां दर्शयति। किं कथयति, युधा शुक्रा नाम एतत् शब्दद्वयं यद् वर्तते इति आभ्यां द्व्यचः इति ढक् कथयति। व्याख्याता कथयति, युधायाः अपत्यं शुक्रायाः अपत्यम् इति विग्रहे तन्नामिकाणं बाधित्वा, तन्नामिकः अण् अपि अस्माभिः पूर्वं पठितः वर्तते। तम् अणं प्रबाध्य प्रकृते द्व्यचः इति ढकि का स्थितिः जाता, एकं चिन्तयन्तु, अपरत्रापि तथैव स्थितिः। युधा ढक् एयादेशे युधा एया आदिवृद्धिः अपि खलु भविष्यति। यौधा एय यस्य चेति इकारलोपे आदिवृद्धिः। अतः यस्य चेति अकारलोपे नाम अकारः तत्र यस्य चेत्यनेन दीर्घोऽपि गृह्यते। अतः यौध् एय यौधेय इति अग्रे कथयति। यौधेयशब्दात् शौक्रे एवमेव शौक्रेय इत्यपि सेत्स्यति। शौक्रेयशब्दाच्च अग्रे कथयति। मूले उक्तवान् किं पश्यन्तु, तत्र
पर्श्वादियौधेयादिभ्योऽणयुम् इत्यञ् तद् मूले कथयति पर्श्वादियौधेयादिभ्योऽणयुम् इति स्वार्थे तद्राजसंज्ञके पाञ्चमिके अयं स्वार्थे वर्तते अयं प्रत्ययः तद्राजसंज्ञकश्च क्व पञ्चमाध्याये वर्तते परन्तु पञ्चमाध्यायस्य तृतीयपादस्य सप्तदशोत्तरशततमं सूत्रमिदं वर्तते पाञ्चमिके ऐ यस्येति च इत्याकारलोपे शारङ्गरवाद्यः इति ङीनि यौधेयी शौक्री इति रूपमिति भावः अस्तु एतत् अत्र अस्ति कश्चन विचारः अग्रेपि अस्य विचारस्य यौधेयादीनां शब्दानां वयं विचारम् अग्रिमे पाठे एव करिष्यामः अद्य तावत् एतावदेव भवतु अत्रैव मङ्गलं कुर्मः अत्र विचारः कर्तव्यः अस्ति मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः एवञ्च अपत्याधिकारप्रकरणस्य अस्य तत्र 43 पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः।